तुलसीदास कृत रामचरितमानस के सुंदरकांड के काव्य रूपांतरण का द्वितीय सर्ग आपने देखा सुना। लंका का एक पहाड़ी पर चढ़कर के किस तरह से दर्शन किया और वहाँ का वर्णन किया। आगे अब द्वितीय सर्ग प्रारंभ होता है। अथ दृष्ट्वा पुरोरक्षान् हनुमानानित्यचिन्तयत् लघिष्ठं रूपमास्थाय नगरे प्रवशाम्यहम् मसीवर्णं तदा रूपं धृत्वा पवनसंभवा मामनाम्र देवं नरहरिं ध्यात्वा लङ्कायां प्राविशत् ततः मामनादित्य रे मूढ लङ्कां विशति निर्भयः लङ्कनी तमवापेति निश्चरी पापरूपिणी रे न जानामि कुर्बुद्धे रे न जानामि दुर्बुद्धे मत प्रभावं मनागपि तस्करो त्रस्य मे भक्ष्यो भवतीति विनिश्चितम् देहं यस्य कपिरश्रेष्ठो मुष्टिकां प्रजघानः वमन्तो रुधिरं चास्यात्पतत्यो पृथिवीतले पुनः सहसोत्थाय लङ्कनी नाम राक्षसी हस्तौ संयोज्य सभया विनयेनेदमब्रवीत् यस्मिन् काले रावणाय वरं दत्ता शम्भुवः मदेव मां समालोक्य गच्छन्तीं कथितद्विदं मानुषं रूपो माश्रित्य त्रेतायां रामलक्ष्मणौ स्वभक्तानां च देवानां हितावतरिष्यतः हित्वा सीतां रामपत्नीं लङ्कां नेष्यति रावणः तान् दृष्टुं रामचन्द्रः स्वदूतं प्रेषयिष्यति धीरस्य कपिवीरस्य यस्याघातेन राक्षसी वैकल्यमेष्यति यदा तदा रक्षकुलक्षयः धन्यास्मि मे गृहपुण्यं नामुषेति वचो मम यन्मयालोचनाभ्यां त्वं रामदूतो अवलोकितः स्वर्गापवर्गयो सौख्यं तुलायां मधुरोपितं शतां संगेन चाल्पेन न तौल्यमधिगच्छति तो हृदि सम्प्राप्य मे रामं कौशलाधिपतिं वरं प्रविश्य नगरे वीर सर्वं कार्यं विधीयताम् विषं सुधारिपुमित्रं सागरो गोस्पदं भवेत् अग्निशीतो लघुर्मेरु रामचन्द्र कृपेक्षणा
अतिलम्बितनुर्कृत्वा वायुपुत्रप्रतापवान् स्मत्वा श्रीराम पादाब्जं नगरे प्रविवेश च दशाननस्य भवने अभक्तवेशगतस्तथा तत्र निरीक्ष्य वैदेहीं हृदये समचिन्तयत् अत्रापि नास्ति वैदेही मामनुवेष्टि समागता कुत्र यामि क्व पश्यामि क्व सीतामापुमामहम् अविलोक्येवं चेत् सीतां गच्छेयं पुनरप्यहं दर्शयिष्यामि वदनं कथं रामस्य सम्मुखे मम हास्यं करिष्यन्ति नूनं सर्वे बलिमुखा रामानुजस्य सौमित्री रवश्यं दर्शयेत् भयम् जामवान् जानकी क्षेमं मामुपेत्यानुपृच्छते किम् उत्तरं तस्य दात्ते तत्र गत्वा यदात्यहम् निश्चरा बहवश्चात्र निवस्यन्ति भयङ्करः तेषामेकगोमोऽप्यत्र धीता वार्ता च भाषते कं पृच्छेयं यथोत्कौचं कस्यैदध्यामहं किल यः सीतां रामचन्द्रस्य भार्यां मामथ दर्शयेत् मृगयित्वा प्रतिग्रहं दृष्ट्वा योधान् बहुस्ततः उत्समनान्न रामस्य पत्नीं सीतां न दृष्टवान् ततो विलोकयामास गृहमेकं सुशोभनं यत्र निरमापितं नासीत् यत्र निरभापितं चासीत् भिन्नश्रीहरिमन्दिरं रामनामाङ्कितस्तत्र तुलसीवृक्ष संयुतम् अवतीर्ण शोभाढ्यं दृष्ट्वा प्रीतो भवत्कपिः ततः सा चिन्तयामास सन्ति रक्षो गणा इह क्व सज्जनानामवासो लङ्कायां बत सम्भवेत् एवं चित्ते तर्कयति तत्र स्थे पवनात्मये रावणस्यानुजस्याधु अवर्धत विभीषणः ययाप राम रामेति शयनादत्यस्तदा ततो विज्ञाय तं सन्तं जहर्षं हनुमांस्तदा ततो वैषादुषं सर्गात् कार्यहानिर्भयवा जायते हनुमान् ब्राह्मणो भूत्वा श्रावय वचनं तदा वचा श्रुत्वा समुत्थाय समायातो विभीषणः प्रणम्य कुशलं दृष्ट्वा पृष्ट्वा प्रणम्य कुशलं पृष्ट्वा पुनरुचे विभीषणः वृत्तं कथय वो विप्र
कोशी कस्मादिहागतः अवश्यं हरिभक्तेषु स्वको त्वं कोऽपीति निश्चितं त्वयि प्रीतिर्मम हृदि प्रपीतिरपि जायते मदवा त्वं रामचन्द्रस्य भक्तो दीनानुरागिणः महाभागं विधातुं मां मत्समीपे समागता ततो हनुमन्ता प्रोक्तं रामवृत्तं स्वनाम च श्रुत्वा तद पुलकितनुः स्मृत्वा रामगुणान् धृतः ततो हनुमता पृष्ठा सखेशः निशाचरे नक्तम् इदं निवसन्ति धर्मं पालयते कथम् विभीषणस्ततो वाचो चदन्तयेषु रसना यथा दीना वसति भो वीर तथैव निवसाम्यहं भ्रातृज्ञात्वा सावनाथं कदापि चारगुन्वया वराके मय कारुण्यं कुर्यादिति वदद्रुतम् तामसीयं तनुमस्ति साधनं नापि विद्यते श्रीरामस्य पदाम्भोज प्रीतिस्थत्वान्तेऽपि मे नहि अद्याशा मे समुत्पन्ना भवतो दर्शनादियं करिष्यति दयां रामो मयि नात्र विचारणः भवादृशां सज्जनानां श्रीरामस्य कृपां विना दर्शनं दुर्लभं लोके तत्प्राप्यो वेयतस्तदा रामस्यानुग्रहेणैव भवता दर्शितं वपुः अन्यथा गमनं तेऽत्र कर्ता कस्मात् किं भवेदिदम् ततो ब्रवीवायुपुत्रो विभीषणसखे शृणु प्रीतिभक्तेषु सततं रामचन्द्रः करोति कथं याहं कुलीनः कपिः नो चोदितचञ्चलः प्रातयोर्मम तामाह सा तेनाप्येति भोजनम् तस्मिन् दिने महानीच ईदृशीहं न संशयः तादृशे सेदमे रामो मयि किन्ना करोत् कृपाम् एवं मुक्त्वा गुणस्तस्य स्मारं पुनः पुनः आञ्जनेयो महाबाहुर्भवत् साधुलोचनः विभीषणं पुनर्वाच हनुमान् निहतपिता अपरं शृणु रामस्य प्रभुत्वं गदतो मम सदा ददाति दीनोभ्यो गौरवं महदव्रत इदं विधं समास्वामिनं ये ज्ञात्वा कुर्वन्ति नो हितं विस्मृत्य
प्रत्ययं प्रवर्तन्ते नित्यं वैषयिके सुखे दुःखं लभन्ते ते नूनम् अस्मिन् संसारसागरे कुर्वन् रामकथामेकं श्रुतिसौख्यावपापतु ततो विभीषणा प्राह सीता विषयिकां कथां यथा सा जानकी तत्र रुद्ध्वा तिष्ठति कानने श्रुत्वा तं हनुमानानुचे विदक्षेऽहं च जानकीं तस्या संदर्शने युक्ति विभीषण उवाच तां निशम्यां जने पुत्रा प्रपतेस्तस्य चाज्ञया विभीषणोक्तं रूपं च कृत्वा तत्र जगाम च अशोककानने यत्र श्रीरामो महिषी स्थिता दृष्ट्वा तां मनसा तत्र प्रणम्य कपिकुञ्जरः द्वय्यामोयापमास यामेयास्तसंसितः कृशाङ्गयष्टिशिरसिः जटासेळीधराम्बरां रामचन्द्रस्य गुणश्रेणी जपन्तीं दीनमानसाम् श्रीरामचन्द्रपदयोः निरमग्ना शुचिमानसां निरीक्ष्यमाणं स्वपक्षे निम्नदृष्टिमधुमुखी